श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः। प्रहृष्टवदन श्रीमान् सुरसां वाक्यमब्रवीत् प्रहृष्टवदन श्रीमान् सुरसां वाक्यमब्रवीत् रामो दाशरथि श्रीमान् प्रविष्टो दण्डकावनम् रामो दाशरथि श्रीमान् प्रविष्टो दण्डकावनम् प्रहृष्टवदन श्रीमान् सुरसां वाक्यमब्रवीत् रामो दाशरथि श्रीमान् प्रविष्टो दण्डकावनम्। लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्य सीता हृता भार्या रावणेन यशस्विनी तस्या सकाशं दूतोऽहम् गमिष्ये रामशासनात् तस्या सकाशं दूतोऽहम् गमिष्ये रामशासनात् तस्य सीता हृता भार्या रावणेन यशस्विनी तस्या सकाशं दूतोऽहम् गमिष्ये रामशासनात्। कर्तुमर्हसि रामस्य साख्यं विषयवासिनी कर्तुमर्हसि रामस्य साख्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् कर्तुमर्हसि रामस्य साध्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम्
आगमिष्यामि ते वक्त्रम् आगमिष्यामि ते वक्त्रम् सत्यं प्रतिशृणोमि ते सत्यम् प्रतिशृणोमि ते आगमिष्यामि ते वक्त्रम् आगमिष्यामि ते वक्त्रम् सत्यं प्रतिशृणोमि ते सत्यम् प्रतिशृणोमि ते एवमुक्ता हनुमता एवमुक्ता हनुमता सुरसा कामरूपिणी सुरसा कामरूपिणी एवमुक्ता हनुमता एवमुक्ता हनुमता सुरसा कामरूपिणी सुरसा कामरूपिणी आगमिष्यामि ते वक्त्रम् सत्यम् प्रतिशृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीनातिवर्त्मे माम् अब्रवीणातिवर्ते माम् कश्चिदेष वरो मम कश्चिदेशवरो मम अब्रवीनातिवर्तेन्माम् अब्रवीणातिवर्तेन्माम् कश्चिदेष वरो मम कश्चिदेशवरो मम तं प्रयान्तं समुद्वीक्ष्य तम् प्रयान्तम् समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् सुरसा वाक्यमब्रवीत् तं प्रयान्तं समुद्वीक्ष्य तम् प्रयान्तम् समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् सुरसा वाक्यमब्रवीत् अब्रवीणातिवर्तेन्माम् कश्चिदेशवरो मम तम् प्रयान्तम् समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना वै बलम् जिज्ञासमाना वै नागमाता हनुमतः नागमाता हनुमतः बलं जिज्ञासमाना वै बलम् जिज्ञासमाना वै नागमाता हनुमतः नागमाता हनुमतः प्रविश्य वदनं मेद्य प्रविश्य वदनम् मेद्य गन्तव्यं वानरोत्तम गन्तव्यम् वानरोत्तम प्रविश्य वदनं मेद्य प्रविश्य वदनम् मेद्य गन्तव्यं वानरोत्तम गन्तव्यम् वानरोत्तम बलम् जिज्ञासमाना वै नागमाता हनुमतः प्रविश्य वदनम् मेद्य गन्तव्यम् वानरोत्तम वर एष पुरा दत्तो वर एष पुरा दत्तो मम धात्रेति सत्वरा मम दात्रेति सत्वरा वर एष पुरा दत्तो वर एष पुरा दत्तो मम धात्रेति सत्वरा मम दात्रेति सत्वरा व्याधाय वक्त्रं विपुलम् व्याधाय वक्त्रम् विपुलम् स्थिता सा मारुतेः पुरः स्थिता सा मारुते पुरः व्याधाय वक्त्रं विपुलम् व्याधाय वक्त्रम् विपुलम् स्थिता सा मारुतेः पुरः स्थिता सा मारुते पुरः वर एष पुरा दत्तो मम दात्रेति सत्वरा व्याधाय वक्त्रम् विपुलम् स्थिता सा मारुते पुरः एवमुक्तः सुरसया एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः क्रुद्धो वानरपुङ्गवः एवमुक्तः सुरसया एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रम् अब्रवीत् कुरु वै वक्त्रम् येन मां विषहिष्यसे येन माम् विषहिष्यसे अब्रवीत् कुरु वै वक्त्रम् अब्रवीत् कुरु वै वक्त्रम् येन मां विषहिष्यसे येन माम् विषहिष्यसे एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रम् येन माम् विषहिष्यसे इत्युक्त्वा सुरसां क्रुद्धो इत्युक्त्वा सुरसाम् क्रुद्धो दशयोजनमायताम् दशयोजनमायताम्
इत्युक्त्वा सुरसां क्रुद्धो इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायताम् दशयोजनमायताम् दशयोजनविस्तारो दशयोजनविस्तारो बभूव हनुमांस्तदा बभूव हनुमांस्तदा दशयोजनविस्तारो दशयोजनविस्तारो बभूव हनुमांस्तदा बभूव हनुमांस्तदा इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायताम् दशयोजनविस्तारो बभूव हनुमांस्तदा तं दृष्ट्वा मेघसङ्काशम् तं दृष्ट्वा मेघसङ्काशम् दशयोजनमायतम् दशयोजनमायतम् तं दृष्ट्वा मेघसङ्काशम् तं दृष्ट्वा मेघसङ्काशम् दशयोजनमायतम् दशयोजनमायतम् चकार सुरसाप्यास्यम् चकार सुरसाप्यास्यम् विंशद्योजनमायतम् विंशद्योजनमायतम् चकार सुरसाप्यास्यम् चकार सुरसाप्यास्यम् विंशद्योजनमायतम् विंशद्योजनमायतम् तं दृष्ट्वा मेघसङ्काशम् दशयोजनमायतम् चकार सुरसाप्यास्यम् विंशद्योजनमायतम् तद्दृष्ट्वा व्यादितं चास्यम् तद्दृष्ट्वा व्यादितं चास्यम् वायुपुत्रः सुबुद्धिमान् वायुपुत्रः सुबुद्धिमान् तद्दृष्ट्वा व्यादितं चास्यम् तद्दृष्ट्वा व्यादितं चास्यम् वायुपुत्रः सुबुद्धिमान् वायुपुत्रः सुबुद्धिमान् दीर्घजिह्वं सुरसया दीर्घजिह्वं सुरसया सुघोरं नरकोपमम् सुघोरं नरकोपमम् दीर्घजिह्वं सुरसया दीर्घजिह्वं सुरसया सुघोरं नरकोपमम् सुघोरं नरकोपमम् तद्दृष्ट्वा व्यादितं चास्यम् वायुपुत्रः सुबुद्धिमान् दीर्घजिह्वं सुरसया सुघोरं नरकोपमम् ससंक्षिप्यात्मनः कायम् ससंक्षिप्यात्मनः कायम् जीमूत इव मारुतिः जीमूत इव मारुतिः ससंक्षिप्यात्मनः कायम् ससंक्षिप्यात्मनः कायम् जीमूत इव मारुतिः जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्टमात्रकः बभूवाङ्गुष्टमात्रकः तस्मिन् मुहूर्ते हनुमान् तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्टमात्रकः बभूवाङ्गुष्टमात्रकः ससंक्षिप्यात्मनः कायम् जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्टमात्रकः सोऽभिपत्याशु तद्वक्त्रम् सोऽभिपत्याशु तद्वक्त्रम् निष्पत्य च महाजवः निष्पत्य च महाजवः सोऽभिपत्याशु तद्वक्त्रम् सोऽभिपत्याशु तद्वक्त्रम् निष्पत्य च महाजवः निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमान् अन्तरिक्षे स्थितः श्रीमान् इदं वचनमब्रवीत् इदं वचनमब्रवीत् अन्तरिक्षे स्थितः श्रीमान् अन्तरिक्षे स्थितः श्रीमान् इदं वचनमब्रवीत् इदं वचनमब्रवीत् सोऽभिपत्याशु तद्वक्त्रम् निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमान् इदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रम् प्रविष्टोऽस्मि हि ते वक्त्रम् दाक्षायणि नमोऽस्तु ते दाक्षायणि नमोऽस्तु ते प्रविष्टोऽस्मि हि ते वक्त्रम् प्रविष्टोऽस्मि हि ते वक्त्रम् दाक्षायणि नमोऽस्तु ते दाक्षायणि नमोऽस्तु ते
गमिष्ये यत्र वैदेही गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव सत्यश्चासीद्वरस्तव गमिष्ये यत्र वैदेही गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव सत्यश्चासीद्वरस्तव प्रविष्टोऽस्मि ते वक्त्रम् दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तम् तं दृष्ट्वा वदनान्मुक्तम् चन्द्रं राहुमुखादिव चन्द्रम् राहुमुखादिव तं दृष्ट्वा वदनान्मुक्तम् तं दृष्ट्वा वदनान्मुक्तम् चन्द्रं राहुमुखादिव चन्द्रम् राहुमुखादिव अब्रवीत् सुरसा देवी अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् स्वेन रूपेण वानरम् अब्रवीत् सुरसा देवी अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् स्वेन रूपेण वानरम् तं दृष्ट्वा वदनान्मुक्तम् चन्द्रम् राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठ अर्थसिद्धे हरिश्रेष्ठ गच्छ सौम्य यथा सुखम् गच्छ सौम्य यथा सुखम् अर्थसिद्ध्यै हरिश्रेष्ठ अर्थसिद्धे हरिश्रेष्ठ गच्छ सौम्य यथा सुखम् गच्छ सौम्य यथा सुखम् समानयस्व वैदेहीं समानयस्व वैदेहीं राघवेण महात्मना राघवेण महात्मना समानयस्व वैदेहीं समानयस्व वैदेहीं राघवेण महात्मना राघवेण महात्मना अर्थसिद्धे हरिश्रेष्ठ गच्छ सौम्य यथा सुखम् समानयस्व वैदेहीं राघवेण महात्मना तत्तृतीयं हनुमतो तत्तृतीयम् हनुमतो दृष्ट्वा कर्मसु दुष्करम् दृष्ट्वा कर्मसु दुष्करम् तत्तृतीयं हनुमतो तत्तृतीयम् हनुमतो दृष्ट्वा कर्मसु दुष्करम् दृष्ट्वा कर्मसु दुष्करम् साधु साध्विति भूतानि साधु साध्विति भूतानि प्रशशंसुस्तदा हरिम् प्रशशंसुस्तदा हरिम् साधु साध्विति भूतानि साधु साध्विति भूतानि प्रशशंसुस्तदा हरिम् प्रशशंसुस्तदा हरिम् तत्तृतीयम् हनुमतो दृष्ट्वा कर्मसु दुष्करम् साधु साध्विति भूतानि प्रशशंसुस्तदा हरिम् जगामाकाशमाविश्य जगामाकाशमाविश्य वेगेन गरुडोपमः वेगेन गरुडोपमः जगामाकाशमाविश्य जगामाकाशमाविश्य वेगेन गरुडोपमः वेगेन गरुडोपमः सेविते वारिधाराभिः सेविते वारिधाराभिः पतगैश्च निषेविते पदकैश्च निषेविते सेविते वारिधाराभिः सेविते वारिधाराभिः पतगैश्च निषेविते पदकैश्च निषेविते जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पदकैश्च निषेविते चरिते कैशिकाचार्यैः चरिते कैशिकाचार्यैः ऐरावत निषेविते ऐरावत निषेविते चरिते कैशिकाचार्यैः चरिते कैशिकाचार्यैः ऐरावत निषेविते ऐरावत निषेविते सिंहकुञ्जर शार्दूल सिंहकुञ्जर शार्दूल पतगोरगवाहनैः पतघोरगवाहनैः सिंहकुञ्जर शार्दूल सिंहकुञ्जर शार्दूल पतगोरगवाहनैः पतघोरगवाहनैः चरिते कैशिकाचार्यैः
ऐरावत निषेविते सिंहकुञ्जरशार्दूल पथघोरगवाहनैः विमानैः सम्पतद्भिश्च विमानैः सम्पदद्भिश्च विमलैः समलङ्कृते विमलैः समलङ्कृते विमानैः सम्पतद्भिश्च विमानैः सम्पदद्भिश्च विमलैः समलङ्कृते विमलैः समलङ्कृते वज्राशनि समाघातैः वज्राशनि समाघातैः पावकैरुपशोभिते पावकैरुपशोभिते वज्राशनि समाघातैः वज्राशनि समाघातैः पावकैरुपशोभिते पावकैरुपशोभिते विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्राशनि समाघातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरलङ्कृते स्वर्गजिद्विरलङ्कृते कृतपुण्यैर्महाभागैः कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरलङ्कृते स्वर्गजिद्विरलङ्कृते वहता हव्यमत्यर्थम् वहदाहव्यमत्यर्थम् सेविते चित्रभानुना सेविते चित्रभानुना वहता हव्यमत्यर्थम् वहदाहव्यमत्यर्थम् सेविते चित्रभानुना सेविते चित्रभानुना कृतपुण्यैर्महाभागैः स्वर्गजिद्विरलङ्कृते वहदाहव्यमत्यर्थम् सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्क ग्रहनक्षत्रचन्द्रार्क तारागणविभूषिते तारागणविभूषिते ग्रहनक्षत्रचन्द्रार्क ग्रहनक्षत्रचन्द्रार्क तारागणविभूषिते तारागणविभूषिते महर्षिगणगन्धर्व महर्षिगणगन्धर्व नागयक्षसमाकुले नागयक्षसमाकुले महर्षिगणगन्धर्व महर्षिगणगन्धर्व नागयक्षसमाकुले नागयक्षसमाकुले ग्रहनक्षत्रचन्द्रार्क तारागणविभूषिते महर्षिगणगन्धर्व नागयक्षसमाकुले विविक्ते विमले विश्वे विविक्ते विमले विश्वे विश्वावसुनिषेविते विश्वावसुनिषेविते विविक्ते विमले विश्वे विविक्ते विमले विश्वे विश्वावसुनिषेविते विश्वावसुनिषेविते देवराजगजाक्रान्ते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे चन्द्रसूर्यपते शिवे देवराजगजाक्रान्ते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे चन्द्रसूर्यपते शिवे विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपते शिवे विताने जीवलोकस्य विधाने जीवलोकस्य वितते ब्रह्मनिर्मिते वितते ब्रह्मनिर्मिते विताने जीवलोकस्य विताने जीवलोकस्य वितते ब्रह्मनिर्मिते वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैः बहुशः सेविते वीरैः विद्याधरगणैर्वरैः विद्याधरगणैर्वरैः बहुशः सेविते वीरैः बहुशः सेविते वीरैः विद्याधरगणैर्वरैः विद्याधरगणैर्वरैः विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैः विद्याधरगणैर्वरैः जगाम
जगामवायुमार्गे च जगामवायुमार्गे च गरुत्मानिव मारुतिः गरुत्मानिव मारुतिः जगामवायुमार्गे च जगामवायुमार्गे च गरुत्मानिव मारुतिः गरुत्मानिव मारुतिः हनुमान् मेघजालानि हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा प्रकर्षन् मारुतो यथा हनुमान् मेघजालानि हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा प्रकर्षन् मारुतो यथा जगामवायुमार्गे च गरुत्मानिव मारुतिः हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा कालागरुसवर्णानि कालागरुसवर्णानि रक्तपीतसितानि च रक्तपीतसितानि च कालागरुसवर्णानि कालागरुसवर्णानि रक्तपीतसितानि च रक्तपीतसितानि च कपिना कृष्यमाणानि कपिना कृष्यमाणानि महाभ्राणी चकाशिरे महाभ्राणी चकाशिरे कपिना कृष्यमाणानि कपिना कृष्यमाणानि महाभ्राणी चकाशिरे महाभ्राणी चकाशिरे कालागरुसवर्णानि रक्तपीतसितानि च कपिना कृष्यमाणानि महाभ्राणी चकाशिरे प्रविशन्नभ्रजालानि प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः निष्पतंश्च पुनः पुनः प्रविशन्नभ्रजालानि प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः निष्पतंश्च पुनः पुनः प्रवृषीन्दुरिवा भाति प्रावृषीन्दुरिवा भाति निष्पतन् प्रविशंस्तदा निष्पतन् प्रविशंसदा प्रवृषीन्दुरिवा भाति प्रावृषीन्दुरिवा भाति निष्पतन् प्रविशंस्तदा निष्पतन् प्रविशंसदा प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन्दुरिवा भाति निष्पतन् प्रविशंसदा प्रदृश्यमानः सर्वत्र प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः प्रदृश्यमानः सर्वत्र प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः भेजेम्बरं निरालम्बम् वेजेम्बरं निरालम्बम् लम्बपक्ष्म इवाद्रिराट् लम्बपक्ष इवादिराट् भेजेम्बरं निरालम्बम् वेजेम्बरं निरालम्बम् लम्बपक्ष इवाद्रिराट् लम्बपक्ष इवादिराट् भेजेम्बरं निरालम्बम् वेजेम्बरं निरालम्बम् लम्बपक्ष इवाद्रिराट् लम्बपक्ष इवादिराट् प्रदृश्यमान सर्वत्र हनुमान् मारुतात्मजः वेजेम्बरं निरालम्बम् लम्बपक्ष इवादिराट्